आगे जय जगन्नाथ। हरि बोलो, हरि हरि बोलो, हरि हरि बोलो। प्रसुतातश्च शाखा गुणा प्रवृद्धा विषया प्रवालासन्ततानि गरमानुबन्धेनि मनोऽस्य लोके नरोपमस्था पदं तात् परिमागिताभ्यं यस्मिन्नदानानि वर्तन्ते भूयः अमेव चाद्यं पुरुषभूता सनातनः मनसश्चानिन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं जलमाप्नोति यस्वापज्वात्मति स्मर गृहे द्वैतानि सन्तोत्रं चक्षुस्पर्शनं च रसनं धारमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते पश्यन्ति ज्ञानचक्षुषः निरन्तो योगिनश्चैन पश्यन्तत्मानमस्थितम् चत्वारमत्मानोरैन पश्यन्ति चेतसः परं तेजो जगन्मानकिलम् गच्छन्नामसि गच्छान्मामुक्तेन विद्यमामगम् रामाविश्वच भूतानि धारय वेदयेश्च सर्वैरहमेव वेद्यो वेदान्तरैव च स्वक्षर उच्यते उत्तमः पुरुषस्तनीयः परमात्मे तु द्रावतः यो लोकत्रयमाविश्य।